मूरग्नये जपद्वे जमाने धस्वाहा ओवाये कामने धस्वाहा स्वादित्याय दिव्ये जमाने धस्वाहा भूर्भुवस्वतन्त्रमते नक्षत्रेभ्यः दिग्भ्यः जमाने धस्वाहा चन्द्रमसे च नक्षत्रेभ्यः च दिग्भ्यः नमः ओम एकं भेदवेन त्वारिपञ्चा घटदत्ता हता धता धता एकादश द्वादशवारत्रेत्वा ओम पूर्णाहुति होमे विनियोगः ओम यज्ञेन यज्ञमायन्त देवासाधिकर्माणिर्धमान्यासन् ते हनागो महिमानसदन्धपूर्वे ओम पूर्वे एतास्यास्मि देवाः स्वाहा यज्ञाय परमात्मने नमः पूर्णाहुतिकाले सुमुहूर्तमस्मिन् भवन्तो पूर्णाहुतिकाले सुमुहूर्तमस्तु आद्यपात्रमुत्तरध्वनिदाय बर्हिते पूर्णपात्रे निधाय पाणिनासदृश्या सदसि सम्मे भूयः सर्वमसि सर्वं मे भूयः पूर्णमसि पूर्णं मे भूयः अक्षरमसि मामे क्षयिताः ब्रह्मणे वरं ददामि ब्रह्मसाधनं देवलसिद्ध्यर्थं यदां चन्द्रज्ञं प्रतिपादयामि ब्रह्मं ब्रह्मादनमसे ब्रह्मं ब्रह्मणे ब्रह्माणम् उद्वासयामि अग्ने विनिर्त्रेण गोपाय गोपाय बन्धुर्विप्रबन्धुर्जयः द्विपदाविरवचन्दः अग्ने देवताग्निभस्ताने विनियोगः ओम अग्ने त्वं अन्ताभद्राता शिवो भवत्याः ओम अग्ने विनिर्त्रेण गोपाय गोपाय बन्धुर्विप्रबन्धुर्जयः द्विपदाविरवचन्दः अग्ने देवताग्निभस्ताने विनियोगः ओम अग्ने त्वं अन्ताभद्राता शिवो भवत्याः यानि कानि जपानानि जन्मान्तरगतानि च तानि तानि विनश्यन्ते प्रदक्षिणपदे पापोऽहं पापकर्माहं पापात्मा पापसम्भवः त्राहि मां कृपया देवा शरणागतवत्सल अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष मां पुरुषोत्तम All of repeated. Om Agnaye Namaha. Om Agnaye Namaha. Om Swasti. Om Swasti. Shraddha. Shraddha. Vedam. Vedam. Yashaha. Yashaha. Prajnam. Prajnam. Vidyam. Vidyam. Buddhim. Buddhim. Shriyam. Shriyam. Balam. Balam. Ayushyam. Ayushyam. Tejaha. Tejaha. Arogyam. Arogyam. Dehi me. Dehi me. Havyavahana. Havyavahana. Dehi me. Dehi me. Mrityunjaya. Mrityunjaya. All of put I think I